ओम गंगणपतये नमः। आज आप दिव्य उच्छिष्ट गणेश महाकवच श्रवण करने वाले हैं। गणेश भगवान का यह कवच अति शक्तिशाली कवच माना जाता है। शत्रुओं के ऊपर विजय प्राप्ति के लिए इस कवच का यदि कोई व्यक्ति अनुष्ठानिक रूप से पाठ करता है, निश्चित ही उसके शत्रुओं के ऊपर विजय प्राप्त होती है और हर तरह के शत्रु समाप्त हो जाते हैं। जिनको भय रहता है अपनी जिंदगी में, नकारात्मक शक्तियों का भय, रोग व्याधि का भय, तंत्र और प्रेत का भय, तमाम प्रकार के संकट विघ्न विपत्तियों का भय, ऐसे व्यक्तियों को यह कवच नित्य प्रतिदिन पाठन करने का प्रयास करना चाहिए। जो लोग पाठन नहीं कर सकते, ऐसे व्यक्तियों को श्रवण करने का प्रयास करना चाहिए। इस कवच के पाठ से और श्रवण से हर तरह की नकारात्मक ऊर्जा दूर होती है, घर की दारिद्रता दूर होती है, कलह कलेश समाप्त होता है, हर दिशा से, हर कोण से और हर प्रकार की विघ्न विपत्ति से हमारी सुरक्षा होती है। कहने का मतलब चारों दिशाओं से हमारी सुरक्षा होती है। गणेश भगवान का यह दिव्य कवच है, सुनिए और गणेश भगवान से प्रार्थना करिए कि हमारे जीवन से हर प्रकार की विपत्ति दूर हो जाए। सुनते रहिए और गणेश भगवान की कृपा प्राप्त करिए। यह गणेश कवच, उच्छिष्ट गणेश कवच हमने लगातार ही श्रवण कराने के लिए उपलब्ध कराया है। भगवान गणेश का ध्यान करते हुए पूर्ण श्रद्धा और विश्वास से श्रवण करिए, निश्चित ही गणेश भगवान की कृपा आपके ऊपर बरसेगी। ओम उच्छिष्ट गणेश कवचम देव्युवाच देव देव जगन्नाथ सृष्टि स्थिति लयात्मक बिना ध्यानम बिना मंत्रम बिना होमम बिना जपम हे निस्मरण मात्रेण लभ्यते च सुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्य जगत्प्रभो। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद् गुह्यतरं महत उच्छिष्ट गणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरेत्। स्नानशौचादिकं नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नोहोस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सठाय च वञ्चकाय बरघ्नाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टै प्रजाप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम्। ॐ अस्य श्री उच्छिष्ट गणेश कवचस्य गणकर्षिः गायत्रीच्छन्दः उच्छिष्ट गणेश देवता बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्ट सिद्धये जपे विनियोगः। कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवी गायत्री छन्दर्षिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्ट गणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वयो सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् अस्थिवक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आश्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्चरत् पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च
पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च सङ्ग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं रद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववरमसुदेवेसि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तः सदा वतु बालचन्दः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदघूणितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पदमासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मत्प्रभुः क्षेत्रयः पिशितं पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तु गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाञ्चिन्तितप्रवदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकागणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवी सह पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदा वतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदा वतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारि स्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परम् स्मरणात् भुजुगजुजत्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजनीयमानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्याणवघातकं सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नले रण्ये सिन्धुतीरे
तीरे सरित्तटे शमशाने दूरदेशे च रणे पर्वत गह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत अनन्तफलदं सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जन्मनि पापिष्ठो जन्मान्ते मूषको भवेत् इति परम रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्ररूपं पठति परम भोगैश्वर्यमोक्षप्रदं च लभति सकल सौख्यं शक्तिपुत्र प्रसादात् इति रुद्रयामलतन्त्रे उमामहेश्वर संवादे उच्छिष्ट गणेश कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ उच्छिष्ट गणेश कवचं देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते च सुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्य जगत्प्रभो ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्यात् गुह्यतरं महत उच्छिष्ट गणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नोहोस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सठाय च वञ्चकाय वरघनाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यान्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजाप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम् ॐ अस्य श्री उच्छिष्टगणेशकवचस्य गणकर्षिः गायत्रीच्छन्दः उच्छिष्टगणेशदेवता हं बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्टसिद्धये जपे विनियोगः कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दऋषिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वयो सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् अस्थिवक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु करणौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आश्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षतु
वक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्चरत् पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च सङ्ग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं रद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववरमसुदेवेसि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः गदाधरः सदा पातु पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तः सदावतु बालचन्दः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदघूणितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पदमासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मत्प्रभुः क्षेत्रयः पिशितं पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तु गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाञ्चिन्तितप्रवदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकागणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवी सः पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारि स्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परम् स्मरणात् भुजुगजुजत्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परशैन्यविदारणं प्रातर्मध्याह्न
सायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजनीयमानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्याणवघातकं सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे शंसाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत अनन्तफलदं सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जनमनि पापिष्ठो जनमान्ते मूषको भवेत् इति पराम रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्ररूपं पठति परम भोगैश्वर्यमोक्षप्रदं च लभति सकल सौख्यं शक्तिपुत्र प्रसादात् इति रुद्रयामलतन्त्रे उमामहेश्वर संवादे उच्छिष्ट गणेश कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ उच्छिष्ट गणेश कवचं देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते च सुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्य जगत्प्रभो ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद् गुह्यतरं महत उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग्जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नोस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सठाय च वञ्चकाय बरघनाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजाप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम् ॐ अस्य श्री उच्छिष्टगणेशकवचस्य गणकर्षिः गायत्रीच्छन्दः उच्छिष्टगणेशदेवता हं बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्टसिद्धये जपे विनियोगः कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दर्षिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वयो सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं
तदबीजं भ्रूमध्ये तारबीजकम् अस्ति वक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु करणौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आश्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्चरत् पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च सङ्ग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं रद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववरमसुदेवेसि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तः सदावतु बालचन्दः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदघूणितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पदमासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मत्प्रभुः क्षेत्रयः पिशितं पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तुः गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाञ्चिन्तितप्रवदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकागणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवी सह पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्व
सर्वतस्तनुं राजद्वारिस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परम् स्मरणात् भुजुगजुजत्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजनीयमानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्याणवघातकं सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे शंसाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत अनन्तफलदं सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जनमनि पापिष्ठो जन्मान्ते मूषको भवेत् इति परम रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्ररूपं पठति परम भोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्र प्रसादात् इति रुद्रयामलतन्त्रे उमामहेश्वर संवादे उच्छिष्टगणेश कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ उच्छिष्टगणेश कवचं देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते च सुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्य जगत्प्रभो ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्यात् गुह्यतरं महत उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग्जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नोहोस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सठाय च वञ्चकाय बरघनाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यान्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजाप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम् ॐ अस्य श्री उच्छिष्टगणेशकवचस्य गणकर्षिः गायत्रीच्छन्दः उच्छिष्टगणेशदेवता बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्टसिद्धये जपे विनियोग
योगः कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवी गायत्री छन्दर्षिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वयो सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् अस्थिवक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आश्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्चरत् पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च सङ्ग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं रद्धि सिद्धिदम् एकान्ते प्रजपेन् मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववरमसुदेवेसि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तः सदावतु बालचन्दः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदघूणितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पदमासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मत्प्रभुः क्षेत्रयः पिशितं पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तुः गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाञ्चिन्तितप्रवदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकागणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चानन
गणश्चतुर्वक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवीः सह पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारि स्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परं स्मरणात् भुजुगजुजत्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजनीयमानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्याणवघातकं सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलेरण्ये सिन्धुतीरे सरित्तटे शंसाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत अनन्तफलदं सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जनमनि पापिष्ठो जनमान्ते मूषको भवेत् इति परम रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्ररूपं पठति परम भोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्र प्रसादात् इति रुद्रयामलतन्त्रे उमामहेश्वर संवादे उच्छिष्टगणेश कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः उच्छिष्टगणेश कवचं देव्युवाच देवदेव जगन्नाथ सृष्टिस्थितिलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते च सुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्य जगत्प्रभो ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्यात् गुह्यतरं महत उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग्जपं चरेत् स्नानशौचादिकं नास्ति नास्ति निर्बन्धनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्रशपथं कृत्वा यदि स्नोहोस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय सठाय च वञ्चकाय बरघ्नाय ब्रह्माणि गमनाय च असक्ताय च क्रूराय गुरुदोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण यान्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजाप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम ईशार
राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलं प्रदम् ॐ अस्य श्री उच्छिष्टगणेशकवचस्य गणकर्षिः गायत्रीच्छन्दः उच्छिष्टगणेशदेवता घं बीजं स्वाहा शक्तिं क्लीं कीलकं सर्वाभीष्टसिद्धये जपे विनियोगः कवचं ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवी गायत्री छन्दर्षिः सदा मुखे हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वयो सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् अस्थिवक्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आश्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गम्बीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्चरत् पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं च तथा कट्यां द्वाऊरु सिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तमुच्छिष्टगणनायकः आपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च सङ्ग्रामे दुष्टकारागृहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यामाभ्यन्तरं पातु सिद्धिबुद्धिर्विनायकः सर्वसिद्धिप्रदं देवी कवचं रद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचमुच्छिष्टगणनायकं सर्ववरमसुदेवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितुं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तः सदावतु बालचन्दः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथश्च मदघूणितलोचनः नारीयो निरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भगवल्लभः जटाधरः सदा पातु मां च किरीटिकः पदमासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरीयुक्तः पातु मां मन्मत्प्रभुः क्षेत्रयः पिशितं पातु मां श्रुतिपाठकः भूषाढ्यस्तु मां पातु नानाभोगसमन्वितः स्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तु गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाञ्चिन्तितप्रवदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्ष
गन्धाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः स्फटिका गणाध्यक्षो रुद्राक्ष गणदैवतः नवरत्न गणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडानन गणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवी सह पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातालस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनुं राजद्वारि स्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्म विष्णु शिवार्चितः फलश्रुति इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथश्च समन्त्रं कवचं परम् स्मरणात् भुजुगजुजत्वं च लभते शाङ्गतां ध्रुवं वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातर्मध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्यां दिवसे रात्रौ पूजनीयमानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्याणवघातकं सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा नलीरण्ये सिन्धुतीरे सरित्तटे शंसाने दूरदेशे च रणे पर्वत गह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेत पिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकिनी डाकिनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवत अनन्तफलदं सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जनमनि पापिष्ठो जनमान्ते मूषको भवेत् इति परम रहस्यं देवदेवार्चनं च कवच परम दिव्यं पार्वती पुत्ररूपं पठति परम भोगैश्वर्यमोक्षप्रदं च लभति सकल सौख्यं शक्तिपुत्र प्रसादात् इति रुद्रयामलतन्त्रे उमामहेश्वर संवादे उच्छिष्ट गणेश कवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः।